Ah, तत्र मिथ्यात्वं साधनं तत्र अपरोक्षतः इत्यादिकं च वक्तव्यं तन्न अध्यक्षपदं महान् संशयः असच्चेत् न प्रतीयेत इति या आपत्तिः भवति तत् समन्वयः शशविषाणे किल कर्तव्यः शशविषाणे समापयामः असत्पदार्थः लिङ्गविवादौ प्रतीयमानत्वाभावान् अत एव अपरोक्षतः अपरोक्षत्वगणित तादृशप्रतीयमानत्वाभावान् भवति प्रथमतः तत्र एकवारं इदानीं शुक्तिरूप्यं सदपि न असदपि न इति वक्ष्यते ननु भोः सत्त्वं परं केनापि न उच्यते असत्त्वं परम् उच्यते किल कथम् असत्त्वं निराक्रियते तदानीं सत्येन न बाध्येत इति एका युक्तिः सत्त्ववादः अपरा युक्तिः असत्येन प्रतीयेत तत्र यदि इदं शुक्तिरूप्यम् असत् स्यात् तर्हि न प्रतीयेत इति वाक्यार्थः तत्र शुक्तिरूप्यमेव शुक्तिरूप्यम् असत्येत् असत्त्वेन अङ्गीकृतं चेत् असत्त्वेन अङ्गीकृतं चेत् तर्हि न प्रतीयत न प्रतीयेत प्रतीयते प्रतीयते परिवसामि प्रतीयते च अतः नास्ति इति परिवसामि इदञ्च शुक्तिरूप्यान्तर्भावेणैव समन्वयः इदानीं तत्र अस्य अस्य अयमाशयः ननुभोः एवम् अपत्यादारभावसम्पादनेन शुद्धरूपमित्यार्थं परं सूच्यते परोक्षभ्रमविषय यत्किञ्चित् मिथ्याभूतवस्तु धर्मधर्मविषयकभ्रमः धूमभ्रमेण अनुमितिः या भवति वन्यमिति तद्विषये उक्तवान् भवतु परन्तु मम नापेक्षितमिति भाति तत्र शुक्तिरूप्यादिकं तैः Thank you.
سجا أبادية
अनिष्टमिदं प्रतीयते खलु भवता इति तत्र आपादस्य अनिष्टत्वं भवति यदा परोक्षब्रह्मविषये धर्मे आपादस्य अनिष्टत्वात् कर्मीयम् आपत्तिः इति प्रश्नस्य आशयः इदानीं के वक्तव्यं तु उच्यते ಅಪರೋಕ್ಷತೆಯ ಪ್ರತೀಯಮಾನ ಇದೆ ಅಂತ ಹೇಳಿದ್ರೆ ಯಾರು ಮರ್ಯಾದೆ
أصبحت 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 أصبح
परोक्ष ब्रह्म विषयत्वम अस्य अस्ति इति कृत्वा परोक्ष ब्रह्म अस्य ब्रह्म विषयत्वम अस्य अस्ति ततो अपरोक्ष ब्रह्म विषयः एषा परोक्ष ब्रह्म विषयः इति वैलक्षण्यम् आदाय वैलक्षण्यं न स्यात् इति नोच्यते वैलक्षण्यम् आदाय एव किल अपरोक्षतः न प्रति एव इति अपरं सूच्यते अन्यथा अपरोक्षतः इति पदस्य वैयक्तिक प्रतीति विषयत्वं चेत् अपरोक्ष प्रतीति विषयत्वमेव तर्हि अपरोक्षता इति किमर्थम् उपादीये अपरोक्षता इति अर्थं तत् व्यावृत्तिं किम् अपरोक्षता इत्यनेन व्यावृत्तिं अप्रोच्यते प्रतिमात्रं नाम
स्वागतं विद्वद्भ्यः श्री प्रह्लादाचार्येभ्यः तत्र ऐदम्बर्येण न्यायमुक्तोक्त व्याहतिविचारः वदद्विपादसत्त्वेन अप्रदीयमानत्वम् इति असत्त्वं परिष्कृत्य व्याहतिपरिहारक्रमः आदत्तः अद्वैतसिद्ध्यादिषु तत्र वदद्विपादसत्त्वेन अप्रदीयमानत्वं न असत्त्वम् इति तत्र हेतुः तरणीयम् असत्त्वेन अप्रदीयमानं चेत् अप्रदीयमानं स्यात् तत्र च अभेदः इति अवद्यमानः तत्र अद्वैतीनाम् उत्तरम् अनुभवः तथा नास्ति यद्यपि न प्रतीयता इत्येव अस्ति तथापि अस्य तात्पर्यं किम् इति चेत् परोक्षतः न प्रतीयता इत्येव तात्पर्यमस्ति एवञ्च वचनपिपादौ सत्त्वेन अप्रतीयमानं चेत् अपरोक्षतः न प्रतीयेत अपरोक्षत्वेन न प्रतीयेत इति अपाद्यपादभावः तथा च न अभेदत्रयो कथम् इति चेत् सत्त्वेन अप्रतीयमानत्वं प्रति अपरोक्षतः प्रतीतिविषयत्वं प्रयुक्तम् इह प्रयोजनाभावः प्रयोजनाभावः एव प्रयोजनाभावः प्रयोगव्याप्या व्याप्याभावः व्याप्याभावः एवञ्च अतः तयोः ऐक्यमपि नास्ति अपाद्यपादभावश्च घटते इति तत्र तदुपरि एवम् आशङ्का कृता अनुभवः यद्यपि अपरोक्षतः न प्रतीयेत इत्युक्तौ युक्तिरूपे व्यभिचारपरिहारः स्यात् नित्यार्थघटक असद्वैलक्षण्यं दृष्टान्ते शुक्तिरूपे नास्ति इति कृत्वा व्यभिचारः अशक्यते तत् निवारणार्थम् असद्वैलक्षण्यमपि शुद्धरूपे अस्ति इति उपपादनार्थम् इयमर्थावृत्तिः प्रमाणत्वेन उदाहरणं तत्र शुद्धरूपे अपरोक्षप्रतीतिविषयत्वमस्ति तच्च वैदिकमिति अतः अपरोक्षप्रतीतिविषयत्वं न स्यादित्यापादने अपादने आपाद्यमनिष्टं भवति अतः अनिष्टम् आपादन अनिष्टापादने निवृत्त्यर्थं प्रतीयते च इति अङ्गीकर्तव्यं तथा च अपरोक्षतः प्रतीयमानत्वं व्यापकं वचनपिपादसत्त्वेन प्रतीयमानत्वमपि अङ्गीकार्यं न मासद्वैलक्षणमपि अङ्गीकार्यमिति न व्यविचारः इति तेषामाशयः तदुपरि अत्र उच्यते परोक्षभ्रमस्थले परोक्षभ्रमविषये प्रातिभाष्य न पक्षान्तरं कृते व्यवहारः नाम बाष्पारोपितधूमभ्रमेण यदि वन्यनिमितिः नाम वन्यभ्रमः वन्यनिमितिः इति वक्तव्यं वन्यभ्रमः इत्युच्यते तादृशवन्यभ्रमविषयीभूत वर्णौ प्रातिभाषिके इदं मिथ्यार्थं कथं वर्तते नैव तत्र असद्वैलक्षण्यं न सिद्धं तत्र असत्त्वम् अभ्युपगच्छामः इति चेत् तत् असद्वैलक्षण्यसाधनार्थं पुनः एवमेव अर्थापत्तिः प्रमाणत्वेन आगन्तव्या यद् आध्रियते एवमेव वक्तव्यं यदि वह्निः प्रतिदव्यपादसत्त्वेन प्रतीयमानरूपः सन् स्यात् तर्हि अपरोक्षतः न प्रतीयेत इति वक्तव्यं तदानीम् अपरोक्षतः न प्रतीयेत इत्यस्य इत्थापत्तिः उच्यते अतः आपादस्य अनिष्टत्वाभावात् अर्थापत्तिः तत्र प्रमाणं न अर्हति इति तदुपरि तस्य ಅಲ್ಲೇ ಎಲ್ಲರೂ ಸ್ನಾನ ಮಾಡಿಸ್ತಾರೆ
يتابعت جديتنا جانتي بكرتي يتابع بلينتا معكم تاتر أبروك شتاء مجد الحديدة قبله أبوتي تسوى منه يتابع شتاء يتابع نسيب جديد كنت أصدت ميبا زيادة يتابع جديد بريرس بي إذن دويت رام أكشبا تدبري نارين الشرمانا يوم قدمتي نبوغ طبعنا وعدي بحاسك بدارت السيس عجي بحاسك تماس منو جدارك بحيك بحيك ايه سهواني هو ابوته ستر بابا ابوته ساتشي مسيمين تترتا عتي كاتشي مشيشه عمدا أنا أقول لك،